ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतये नमः। वरवरद सर्वजनं मे वशमानय स्वाहा। ओम ऐं ह्रीं श्रीं श्रीमात्रे नमः। शिवशक्त्यैकरूपिण्यै नमः। ओम नमः शिवाय। ओम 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 श्री गुरुभ्यो नमः। मुगिलचल्ल वेणुगोपाल दत्तात्रेय स्वामिने नमः। ओम नमः शिवाय। ओम कमलाल श्रीमेरुचक्रमा नमः। ओम श्रीमात्रे नमः। ओम नमः शिवाय। ओम नमः शिवाय। श्री शिव सहस्रनाम స్తోత్రం. విష్ణువు స్తుతించిన శివ సహస్రనామ స్తోత్రం. ఓం నమః శివాయ. శిరస్థాణుః ప్రవర్బాణుః ప్రవరో వరదో వరః సర్వాత్మా సర్వవిఖ్యాతః సర్వసర్వకరో భవః. జటే చర్మే శిఖండే చ సర్వాంగః సర్వాంగః సర్వభావనః. హరిశ్చ హరిణాక్షశ్చ సర్వభూతహర ప్రభుః. ప్రవృత్తిశ్చ నివృత్తిశ్చ నియతః శాశ్వతో ధ్రువః. దశానచారీ భగవానః కచరో గోపో గోచరోర్దనః. అభివాద్యో మహాకర్మా తపస్వీ భూతభావనః. ఉన్మత్తవేష ప్రచ్ఛన్నః సర్వలోక ప్రజాపతిః. మహారూపో మహాకాయో వృషరూపో మహాయశోః. మహాత్మా సర్వభూతశ్చాదిరూపో వామనో మనుః. లోకపాలో తర్హితాత్మా ప్రసాదో హయగర్ధభిః. పవిత్రశ్చ మహాంశ్చైవ నియమో నియమాశ్రయః. సర్వకర్మా స్వయంభూశ్చాదిరాదికరో నిధిః. సహస్రాక్షో విరూపాక్ష సహసో విరూపాక్ష. సోమో నక్షత్ర సాధకః. చంద్ర సూర్య గతిః కేతుర్గ్రహో గ్రహపతిర్వరః. అద్రిరద్ర్యాలయ కర్త మృగబాణార్పణో నగః. మహాతపా ఘోర తపాదీనోదీన సాధకః. సంవత్సరకరో మంత్రః ప్రమాణం పరమం తపః. యోగీ యోజ్యో మహాబీజో మహారేతా మహాతపాః. సువర్ణరేతా సర్వజ్ఞః సుబీజో వృషవాహనః. దశబాహుస్త్వనిమిషో నీలకంఠ ఉమాపతిః. విశ్వరూప స్వయం శ్రేష్టో బలవీరో బలో గణః. గణకర్త గణపతిర్దిగ్వాసాః కామ ఏవ చ. పవిత్రం పరమం మంత్రః సర్వభావకరో హరః. కమండలుధరో ధన్వే బాణహస్తః కపాలవానః. అశనీశతగ్ని ఖడ్గే పట్టిశే చాయుధీ మహానః. శూరహస్తః సురూపశ్చ తేజస్తేజస్కరో నిధిః. ఉష్ణీషీ చ సువక్త్రశ్చోదగ్రో విరతస్తథా. దీర్ఘశ్చ హరికేశశ్చ సుతీర్ఘః కృష్ణ ఏవ చ. శృగాలరూపః సర్వార్ధో ముండః కుండీకమండలుః. అజశ్చ మృగరూపశ్చ గంధధారీ కపద్యపి. ఊర్ధ్వరేతోర్ధ్వలింగా ఊర్ధ్వశాయీ ఊర్ధ్వశాయీ. ఊర్ధ్వరేతోర్ధ్వలింగా ఊర్ధ్వశాయీ నభస్థలః. త్రిజటైశ్చీరవాసాశ్చ రుద్రస్సేనాపతిర్విభుః. అహశ్చరోధనక్తం చ దిగ్మమన్యోర్మదిగ్మన్యోర్వర్చసః. గజః దైత్యః లోకో లోకదాతా గుణాకరః. సింహశార్దూలరూపశ్చ ఆర్ద్రచర్మాంబరావృతః. కాలయోగీ మహానాదః సర్వవాసశ్చతుష్పదః. నిశాచర ప్రేతచారీ భూతచారీ మహేశ్వరః.
बहुभूतो बहुधन सर्वाधारो मितो गतिः नृत्य प्रियो नित्यनत्तो नर्तकः सर्वलासकः घोरो महातपासो नित्यो गिरिचरो नभः सहस्रकस्तो विजयो व्यवसायो जनिन्दितः अमर्षणो मर्षणात्मा यज्ञः कामनाशनः दक्षयज्ञापहारी च सुसहो मध्यमस्तदा तेजोपहारी बलः मुदितोर्दोजितो वरः गम्भीरघोषो गम्भीरबलवाहनः न्यग्रोधरूपो न्यग्रोधो वृक्षकर्णस्थितेर्विभुः सुदीक्ष्णदशनश्चैव महाकायो महाननः विश्वक्सेनो हरिर्यज्ञः संयुगापीडवाहनः तीक्ष्णतापश्च हर्यस्वाः सहायः कर्मकालवितः विष्णुप्रसादितो यज्ञः समुद्रो वडवामुखः हुताशन सहायश्च प्रशान्तात्मा हुताशनः उग्रतेजा महातेजा जयो विजयकालवितः ज्योतिषामयनं सिद्धिः सन्धिर्विग्रह एव च शिखे दण्डे जटे ज्वाले मूर्तिजो मूर्धगो बले वैनवी पणवी ताले कालः कालकटः नक्षत्र विग्रह विधिर्गुणवृद्धिर्लयो गमः प्रजापतिर्दिशा बाहुर्विभाग सर्वतोमुखः विमोचन सुरगणो हिरण्यकवचोद्भवः मेढ्रजो बलचारी च महाचारी स्तुतस्तथा सर्वतूर्यनिनादी च सर्ववाद्यपरिग्रहः व्यालरूपो बिलावासी हेममाली तरङ्गवितः त्रिदस्त्रिकालधृकः कर्म सर्वबन्धविमोचनः बन्धनस्त्वासुरेन्द्राणां युधि शत्रुविनाशनः साङ्ख्यप्रसादो सुर्वासाः सर्वसाधुनिषेवितं प्रस्कन्दनो विभागश्चातुल्यो यज्ञभागवितः सर्वावासः सर्वचारी दुर्वासा वासवो मरः हेमो हेमकरो यज्ञः सर्वधारीति धीरोत्तमधरोत्तमः लोहिताक्षो महांश्च विजयाक्षो विशारदः संग्रहो निग्रह कर्ता सर्पचेरनिवासनः मुख्यो मुख्यश्च देहश्च देहबुद्धिः सर्वकामदः सर्वकामप्रसादश्च सुबलो बलरूपदृकः सर्वकामवरश्चैव सर्वदः सर्वतोमुखः आकाशनिधिरूपश्च निपाति पुरगः खगः रौद्ररूपोऽंशुरादित्यो वसुरस्मिः सुवच्यसि वसुवेगो महावेगो मनोवेगो निशाचरः सर्वावासी श्रियावासी उपदेशकरो हरः मुनिरात्मपतिर्लोके सम्भोज्यश्च सहस्रदः पक्षी च पक्षिरूपी चातिदीप्तो विशाम्पतिः उन्मादो मदनाकारो अर्धार्धकरसोमशः वामदेवश्च वामश्च प्राग्दक्षिणश्च वामनः सिद्धयोगोपकारे च सिद्धः सर्वार्धसाधकः भिक्षुश्च भिक्षुरूपश्च विषाणी मृदुरव्ययः महासेनो विशाखश्च षष्टिभागो गवाम्पतिः वज्रहस्तश्च विष्कम्भे च मोस्तम्भनैव च
ऋतुर्ऋतुकरः कालो मधुर्मधुकरोचलः वानस्पत्यो वाजसेनो नित्यमाश्रमपूजितः ब्रह्मचारी लोकचारी सर्वचारी सुचारवितः ईशान ईश्वरः कालो निशाचारी पिनाकदृकः निमित्तस्थो निमित्तञ्च नन्दिर्नन्दिकरो हरिः नन्दीश्वरश्च नन्दी च नन्दनो नन्दिवर्धनः भगः साक्षी निघन्ता च कालो ब्रह्मविदम्बरः चतुर्मुखो महालिङ्गश्चारुलिङ्गस्तथैव च लिङ्गाध्यक्षः सुराध्यक्षो लोकाध्यक्षो युगावहः बीजाध्यक्षो बीजकर्ताध्यात्मानुगतो बलः इतिहासकरः कल्पो गौतमोऽधजलेश्वरः दम्भो ह्यदम्भो वैदम्भो वैश्यो वैश्यकरः कविः लोककर्ता पशुपतिर्महाकर्ता महौषधिः अक्षरं परमं ब्रह्मा बलवान् शक्र एव च नीतिर्ह्यनीतिः शुद्धात्मा शुद्धो मान्यो मनोगतिः बहुप्रसादस्वपनो दर्पणो दत्त्वमित्रजितः वेदकारः सूत्रकारो विद्वानः समरमर्दनः महामेघनिवासी च महाघोरो वशीकरः अग्निज्वालो महाज्वालो अतिधूम्रो हुतो हविः वृषणः शङ्करो नित्यो वर्चस्वी धूवकेतनः नीलस्तदागलुब्धश्च शोभनो निरवग्रहः स्वस्तिदः स्वस्तिभावश्च भागी भागकरो लघुः उत्सङ्गश्च महाङ्गश्च महागर्भः परो युवा कृष्णवर्णः सुवर्णश्चेन्द्रियः सर्वदेहिनामः महापादो महाहस्तो महाकायो महायशाः महामूर्धा महामात्रो महानेत्रो दिगालयः महादन्तो महाकर्णो महामेढ्रो महाहनुः महानाथो महाकम्बुर्महाग्रीवः श्मशानदृकः महावक्षा महामहोरस्कान्तरात्मा मृगालयः लम्बनो लम्बितोस्तश्च महामायः पयोनिधिः महादन्तो महादंश्रो महाजिह्वो महामुखः महानखो महारोमा महाकेशो महाजटः असपत्नः प्रसादश्च प्रत्ययो गिरिसाधनः स्नेहनो स्नेहनश्चैवाजितश्च महामुनिः वृक्षाकारो वृक्षकेतुरनलो वायुवाहनः मण्डले मेरुधामा च देवदानवदर्पः अथर्वशीर्षसामास्य वृकः सहस्रामिते क्षणः यदुःपादभुजो गुह्य प्रकाशो जङ्गमस्तदा अमोघार्धः प्रसादाश्चाभिगम्य सुदर्शनः उपहारप्रियश्चर्वः कनककाञ्चनस्थिरः नाभिर्नन्दिकरो भाव्यः पुष्करस्तपतिस्थिरः द्वादशस्त्रासनश्चाद्यो यज्ञो यज्ञसमाहितः नक्तं कलिश्च कालश्च मकरः कालपूजितः सगडो गणकारश्च भूतभावनसारथिः भस्मशायी भस्मगोप्ता भस्मभूतस्तरुर्गणः अगणश्चैव लोपश्च महात्मा सर्वपूजितः शङ्कुसम्पन्नः शुचिर्भूतनिषेवितः आश्रमस्थः कपोतस्थो विश्वकर्मावतिर्वरः शाखो विशाखस्ताम्रोष्ठो यमुजालः सुनित्ययः कपिलो कपिलः सूरायुश्चैव परोपरः गन्धर्वो यदि तिष्ठाख्यः सुविज्ञेयः सुसारथिः परश्वधायुधो देवार्धकारी सुबान्धवः कुम्भवीणी महाकोपोद्वरेता जलेशयः
उग्रो वशङ्करो वंशो वंशनादो ह्यनिन्दितः सर्वाङ्गरूपो मायावी सुहृदो ह्यनिलो नलः बन्धनो बन्धकर्ता च सुबन्धनविमोचनः सयज्ञारिः सकामारिः महादंशो महायुधः बाहुस्वनिन्दितः शर्वः शङ्करः शङ्करो धनः अमरेशो महादेवो विश्वदेवः सुरारिः अहेर्बध्नो निर्वृतिश्च चीकितानो हरिस्तदा अदैकपाश्च कापाली त्रिशङ्कुरजितः शिवः धन्वन्तरे धूमकेतुस्कन्दो शैवैश्रवणस्तदा दाता शक्रश्च विष्णुश्च मित्रस्वष्टा ध्रुवोदरः प्रभावः सर्वगो वायुरर्यमा सविता रविः उदग्रश्च विधाता च मान्धाता भूतभावनः रतितीर्थश्च वाग्मी च सर्वकामगुणावगः पद्मगर्भो महागर्भश्चन्द्रवक्त्रो मनोरमः बलवांश्चोपशान्तश्च पुराणः पुण्यचञ्चरी कुरुकर्ता कालरूपे कुरुभूतो महेश्वरः सर्वासयो दर्भशाये सर्वेषां प्राणिनां पतिः देवदेवस्मुखो सक्तः सदसतः सर्वरत्नवितः कैलासशिखरावासी हिमवदस्गिरिसंश्रयः कूलहारी कूलकर्ता बहुविद्यो बहुप्रदः वणिजो वर्धनो वृक्षो नकुलश्चन्दनश्चदः सारग्रीवो महाजत्रो महाजत्रोरलोलश्च महौषधः सिद्धार्थकारी सिद्धार्थश्चन्दो व्याकरणोत्तरः सिंहनाद सिंहदस्रंस्रः सिंहगः सिंहवाहनः प्रभावात्मा जगत्कालस्थालो लोकहितस्तरुः सारंगो नवचक्राङ्गः केतुमाली सभावनः भूतालयो भूतपतिरहोरात्रमनिन्दितः वाहिता सर्वभूतानां निलयश्च विभुर्भवः अमोघः संयतो यस्वो भोजन प्राणधारणः धृतिमानः प्रमतिमानः दक्ष सत्कृतश्च युगाधिपः गोपालिर्गोपतिर्ग्रामो गोचर्मवसनो हरः हिरण्यबाहुश्च तथा गुहापालप्रवेशिनामः प्रतिष्ठायी महागर्भोजितकामो जितेन्द्रियः गान्धारश्च सुरालश्च तपः कर्मरतिर्धनुः महागीतो महानृत्यो नृत्यो अप्सरो गणसेवितः महाकेतुर्धनुर्दातुर्नैकसानूचरश्चलः आवेदनीयावेशः सर्वगन्धसुखापहः तोरणस्तारणो वायुः परिधावति चैकतः संयोगो वर्धनो वृद्धो महावृद्धो गणाधिपः नित्यात्मसहायश्च देवासुरपतिः पतिः युक्तश्च युक्तबाहुश्च द्विविधश्च सुपर्वणः आषाढश्च सुषाढश्च ध्रुवो हरिर्हणो हणोररः वपुरावर्तमानेभ्यो वसुश्रेष्ठो महापदः शिरोहारे विमर्शिश्च सर्वलक्षणभूषितः अक्षश्च रथयोगी च सर्वयोगी महाबलः समाम्नायो समाम्नायस्तेर्देवो महारथः निर्जीवो जीवनो मंत्रः सुभाक्षो बहुकर्कशः रत्नप्रभूतो रत्नांगो महार्णवनिपानवितः मूलो विशालो ह्यमृतो व्यक्ताव्यक्तस्तपोनिधिः आरोहणो निरोहश्च जलहरी महातपः सेनाकल्पो महाकल्पो युगायुगकरो हरिः
युगरूपो महारूपो पवनो गहनो नगः न्यायनिर्वापणपादः पण्डितो ह्यचलोपमः बहुमालो महामालः सुमालो बहुलोचनः विस्तारो लवणकोपककुसुमः सफलोदयः वृषभो वृषभाङ्काङ्गो मणिबिल्वो जटाधरः इन्दोर्विसर्वः सुमुखः सुरः सर्वायुधः सहः निवेदनसुधाजातः सुगन्धारो महाधनुः गन्धमाली च भगवानः उत्तानः सर्वकर्मणामः मन्धानो बहुलो बाहुः सकलः सर्वलोचनः करस्ताले करस्ताले ऊर्ध्वसंहननो बकः छत्रां सुचत्रो विख्यातः अर्वलोकाश्रयो महानः मुण्डो विरूपो विकृतो दण्डिमुण्डो विकुर्वणः अर्यक्षकुकुकुभो वज्रे दीप्तजिह्वसहस्रपातः सहस्रमूर्धा देवेन्द्रः अर्वदेवमयो गुरुः सहस्रबाहुः सर्वाङ्गः शरण्यः सर्वलोककृतः पवित्रं किमधुर्मन्त्रम् अनिष्टः कृष्णपिङ्गलः ब्रह्मदण्डविनिर्माता शतज्ञे शतपाशदृकः पद्मगर्भो महागर्भो ब्रह्मगर्भो जलोद्भवः गवसे ब्रह्मकृदः ब्रह्मा ब्रह्मविदः ब्राह्मणो गतिः अनन्तरूपो नैकात्मा दिग्मजे तेजा स्वयंभुवः ऊर्ध्वगात्मा वातरंभो मनोजवः चन्दनी पद्ममालावर्यः सुरभ्युत्तरणो नरः कर्णिकार महास्रग्वे नीलमौलिपिराकदृकः उमापतिरुमाकान्तो जाह्नवी दृगुमाधवः वरावराहो वरदो वरेशस्वमहास्वरः महाप्रसादो दमनशत्रुः श्वेतपिङ्गलः प्रीतात्मा प्रयतात्मा च संयुतात्मा प्रधानदृकः सर्वपाशस्तु सुतस्थाख्यो धर्मसाधारणो वरः चराचरात्मा सूक्ष्मात्मा सुवृषो भो वृषेश्वरः साद्वर्षिर्वसुरादित्यो विवस्वानः सवितामृतः व्यासः सर्वस्य संक्षेपो विस्तारः पर्ययो नयः ऋतुः संवत्सरो मासः पक्षसंख्या समापनः कलाकाष्ठालवो मात्रा मुहूर्तोः क्षपाक्षणा विश्वक्षेत्रं प्रजाबीजं लिङ्गमाद्यस्वरेन्दितः सदसदः व्यक्तमव्यक्तं पिता माता पितामहः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपमः निर्वाणं प्रह्लादनं चैव ब्रह्मलोकः परागतिः देवासुरविनिर्माता देवासुरपरायण देवासुरगुरुर्देवो देवासुरनमस्कृतः देवासुरमहामात्रो देवासुरगणाश्रयः देवासुरगणाध्यक्षो देवासुरगणाग्रणीः देवातिदेवो देवर्षिर्देवासुरवरप्रदः देवासुरेश्वरो देवो देवासुरमहेश्वरः सर्वदेवमयोचिन्त्यो देवतात्मात्मभवसम्भवः उद्भिदस्त्रिक्रमो उद्बलस्त्रिक्रमो वैद्यो व्यरजो वरः ईड्यो हस्ते सुरव्याघ्रो देवसिंहो नरऋषभः विबुधाग्रवरश्रेष्ठः सर्वदेवोत्तमोत्तमः प्रयुक्तशोभनो वज्ञैशानः प्रभुरव्ययः गुरुः कान्तो निजः सर्गः पवित्र सर्ववाहनः शृङ्गी शृङ्गप्रियो बभ्रो राजराजोऽधिरामयः अभिरामः सुरगणो विरामः सर्वसाधनः ललाटाक्षो विश्वदेहो हरिणो ब्रह्मवर्चसः स्थावराणां पतिश्चैव नियमेन्द्रियवर्धनः सिद्धार्थ सर्वभूतार्दो चिञ्चः
सत्यव्रतः शुचिः व्रताधिपः परं ब्रह्म मुक्तानां परमागतिः विमुक्तो मुक्ततेजश्च तेजश्च श्रीमान श्रीवर्धनो जगतः श्रीमानः श्रीवर्धनो जगतः ॐ नमः इति व्रताधिपः परं ब्रह्म मुक्तानां परमागतिः विमुक्तो मुक्ततेजश्च श्रीमान श्रीवर्धनो जगतः व्रताधिपः परं ब्रह्म मुक्तानां परमागतिः विमुक्तो मुक्ततेजश्च श्रीमान श्रीवर्धनो जगतः श्रीमान श्रीवर्धनो जगतः ॐ नमः इति श्री महाभारते अनुशासन पर्वे श्री शिवसहस्रनाम स्तोत्रं संपूर्णं। మహావిష్ణువు శివుని ప్రార్థించినటువంటి ఈ మహాస్తోత్రాన్ని విన్నవారికి ఆయురారోగ్య ఐశ్వర్యాభివృద్ధి కలుగుతుంది, శివ విష్ణువుల యొక్క అనుగ్రహం కలుగుతుంది. శుభం భూయాత్. లోకా సమస్తా సుఖినో భవంతు, లోకా సమస్తా సుఖినో భవంతు, లోకా సమస్తా సుఖినో భవంతు. ఓం శాంతి శాంతి శాంతి. స్వస్తి.